ॐ शुक्लांबरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। ॐ शान्तिः शान्तिः शान्तिः। वयम् इदानीं अस्माकं कारकवर्गस्य आरम्भं कुर्मः। गतसप्ताहे अहम् एकं मम ध्वनिः सम्यक् श्रूयते खलु? कापि समस्या नास्ति न? सम्यक् अस्ति। अस्तु अस्तु। न मध्ये मम आडियो मम लैपटॉप मध्ये ऑडियो समस्या आसीत् तेन कारणेन। तर्हि इदानीं गतसप्ताहपर्यन्तं वयं द्वितीया विभक्तेः तत्र विवरणं वयं दृष्टवन्तः। तत्र कारकविभक्ति इति विषयस्य सामान्यतः अस्माकं तत्र अध्ययनम् अभवत्। कारकविभक्तयः तत्र कारकविभक्ति द्वितीया, अनन्तरं तत्र कारकविभक्तेः भिन्न तत्र द्वितीया कारकद्वितीयायाः भिन्न विशेषान् अपि वयं तत्र दृष्टवन्तः। यदा कर्तुरीप्सिततमं कर्म, तथा युक्तं च अनीप्सितम्, अकथितं च, गतिबुद्धिप्रत्यवसानार्थक शब्दकर्माकर्मकाणाम् अणिकर्तासरणौ हृक्रोरन्यतरस्याम् अधिशिङ्स्तासां कर्म, पुनः तदनन्तरम् अन्तिमम् उपान्वध्याङ्वसः इति तत्र वयं पठितवन्तः। तावत्पर्यन्तम् अस्माकम् अभवत्। इदानीम् अस्माभिः तर्हि तेन सह उपान्वध्याङ्वसः इति तेन सह अभिनिविशश्च इति सूत्रमपि वयं दृष्टवन्तः। अभिनिविशश्च इत्यपि वयं पठितवन्तः। तर्हि एतावत् वस्तुतः अस्माकं तत्र कारकद्वितीया इति विषयः तावान् तत्र अस्ति, ते विषयाः अत्र समाप्ताः। इदानीम् अस्माभिः इतः अग्रे उपपदविभक्ति उपपदद्वितीया इति विषयः द्रष्टव्यः। उपपदद्वितीया इति तत्र वयम् एकैकं वयं पश्यामः। तत्र अहं स्क्रीन् शेर् करिष्यामि। उपपदद्वितीया इति अस्ति तत्र। तत्र कानिचन वाक्यानि तत्र सन्ति, ततः वयम् अद्य आरम्भं कुर्मः। तत्र प्रथममस्ति मासं मङ्गलोत्सवः इति एकः प्रयोगः। द्वितीयमस्ति सप्ताहम् अधीते। तृतीयशब्दः वाक्यं मासं गुडधानाः, योजनं कुटिला नदी, योजनं पर्वतः इत्यादि कानिचन वाक्यानि तत्र दत्तानि सन्ति। सर्वत्र क्रियापदं तु अस्ति इति वा भवति इति वा वर्तते इति वा अस्माभिः अध्येयं। तत्र एतत् किम् अस्ति? मासं मङ्गलोत्सवः, सप्ताहमधीते, मासं गुडधानाः, योजनं कुटिला नदी, योजनं पर्वतः इत्यादि वाक्यानि तत्र दत्तानि सन्ति। तत्र वैशिष्ट्यं नाम अत्र सर्वत्र द्वितीया विभक्तेः प्रयोगः अस्ति। मासम् इति द्वितीया, सप्ताहम् इति द्वितीया, पुनः मासम् इति द्वितीया, तदनन्तरं योजनम् इति द्वितीया, पुनः योजनम् इति द्वितीया। तत्र मासं, सप्ताहम् इत्यादि कालवाचकशब्दाः। योजनम् इति किं भवति? अध्ववाचकशब्दः। अध्वा इत्युक्ते मार्गः, मार्गपरिमाणवाचकः अस्ति। यदा वयम् इदानीन्तनकाले किलोमीटर्, मीटर्, मैल् इत्यादि यद् वदामः, तस्य तत्र पुरातनकालस्य एक मापनसम्प्रदायः योजनम्
इति अस्ति। योजना इति रामायणे यदा सर्वत्र योजना इति शब्दस्य प्रयोगः दृश्यते। योजनम् इति नपुंसकलिङ्गेपि अस्ति। योजनं कुटिला नदी इति अस्ति। तर्हि शब्दद्वयं प्रकारद्वयं किम्? एकं तु कालवाचकशब्दः, अनन्तरम् अन्यः तु तत्र किमस्ति? अध्ववाचकशब्दाः। अध्वन, अध्वा, अध्वानौ, अध्वानः इति तस्य अध्वा इति अध्वन् इति नकारान्तशब्दः अध्वा, अध्वानौ, अध्वानः इति भवति। अध्वा इत्युक्ते मार्गः इत्यर्थः। तर्हि तत्र कालस्य अध्वनः च गुणेन क्रियया द्रव्येण च निरन्तरसंयोगे गम्ये तत्र किं भवति? अध्वनस्य कालस्य अध्वनस्य च द्वितीया भवति इति नियमः। कालाध्वनोः अत्यन्तसंयोगे इति तत्र व्याकरणनियमः। कालाध्वनोः अत्यन्तसंयोगे इति भवन्तः एतत् सूत्रम् अत्र द्रष्टुं शक्नुवन्ति। कालाध्वनोः अत्यन्तसंयोगे इति अस्ति अत्र सूत्रम्। किमस्ति? कालवाचक कालशब्देभ्यः अध्वशब्देभ्यश्च द्वितीया विभक्तिः भवति अत्यन्तसंयोगे गम्यमाने इति। यदा मासं तत्र किमस्ति? मासं मङ्गलोत्सवः इत्यस्य कः आशयः? मासं मङ्गलोत्सवः इत्यस्य आशयः एषः अस्ति, तत्र पूर्णम् अत्यन्तसंयोगः अस्ति। अत्यन्तसंयोगः इति निरन्तरम् इत्यर्थः। मासं मङ्गलोत्सवः इति मासं पूर्णं प्रतिदिनं तत्र मङ्गलोत्सवः अस्ति इत्युक्ते तन्मध्ये एकदिनमपि तत्र ब्रेक् नास्ति इत्यर्थः। सप्ताहम् अधीते इति पश्यतु, तत्र अत्यन्तसंयोगं दर्शयति। सप्ताहम् अधीते, सप्ताहम् अधीते इति तत्र सप्ताहं यावत् प्रतिदिनम् अध्ययनं करोति, अत्यन्तं संयोगं दर्शयति तत्र। तदेव तत्र अधः अस्ति, पश्यतु, तत्र अत्यन्तसंयोगः इति तत्र उच्यते। तत्र केन? क्रिया गुण द्रव्यैः साकल्येन कालाध्वनोः सम्बन्धः, कालाध्वनोः अत्यन्तसंयोगः इति तस्य आशयः। तत्र एतत् क्रिया, अनन्तरं गुणः, अनन्तरं द्रव्यम् इति। तत्र मासमधीते, संवत्सरमधीते, मासं कल्याणी, संवत्सरं कल्याणी, मासं गुडधानाः इति अस्ति। संवत्सरं गुडधानाः, तत्र एकैकं वयम् उदाहरणं तत्र पश्यामः इति तस्य आशयः। तत्र एतादृशप्रयोगं दर्शयति तत्र, तत्रापि द्वितीया विभक्ति भवति इति आशयः तस्य। द्वितीया विभक्ति भवति। पश्यतु, कालस्य अध्वनोश्च, कालस्य अध्वनश्च गुणेन, गुणवाचकशब्देन, क्रियया, क्रियावाचक द्रव्येण, केनचित् द्रव्येण सह निरन्तरसंयोगे तत्र किं भवति? कालस्य अध्वनश्च द्वितीया भवति। एवं च गुण क्रियाद्रव्यैः कालस्य संयोगे त्रीणि उदाहरणानि तत्र सम्भवन्ति। तत्र उदाहरणानि तत्र प्रथममपि मासं मङ्गलोत्सवः इति प्रथमम् उदाहरणं तत्र पश्यामः। त्रीणि उदाहरणानि तत्र अग्रे दत्तानि सन्ति। कानि तानि इति पश्यामः। कालात्यन्तसंयोगे उदाहरणानि। कालस्य कालात्यन्तसंयोगः, मासं मङ्गलोत्सवः। मासं मङ्गलोत्सवः इत्युक्ते तस्य आशयः कः? मङ्गलं नाम माङ्गल्यं, माङ्गल्यम् इति गुणः अस्ति, कश्चन गुणः अस्ति सः माङ्गल्यं गुणः। माङ्गल्येन निरन्तरसंयोगः मासस्य, अर्थात् प्रतिदिनं, मासस्य प्रतिदिनं मङ्गलमयम् अस्ति। अतः मासात् द्वितीया प्रकृतसूत्रेण। यदा मासं संस्कृतवर्गः इति अस्ति, मासं संस्कृतवर्गः इत्युक्ते किमस्ति? मासे प्रतिदिनं संस्कृतवर्गः भवति, निरन्तरवर्गः इति। तदेव अत्यन्तसंयोगमिति नैरन्तर्यं दर्शयति, नैरन्तर्यं दर्शयति। तत्र मासे एकदिनमपि अनपहाय
मंगलोत्सवः इत्यर्थः। मासे एकं दिनमपि अनपहाय न त्यक्त्वा मंगलोत्सवः इत्यर्थः। एवम् अपरम् उदाहरणं पश्यामः। सप्ताहम् अधीते। सप्ताहम् भवताम् इदानीम् एकः प्रश्नः कदाचित् भवितुम् अर्हति, तर्हि यदि अत्यन्तसंयोगः नास्ति चेत् कथं प्रयोगः भवति इति एकः प्रश्नः तु भवितुम् अर्हति। अत्र द्वितीयः अस्ति अत्यन्तसंयोगे। यदि अत्यन्तसंयोगः न भवति तर्हि कथं भवति तस्य प्रयोगः इति एक प्रश्नः तु भवितुम् अर्हति। तस्य उत्तरं तु अहं वदामि। सामान्यतः तत्र षष्ठी विभक्ति भवति, तस्य विवरणम् अग्रिमसूत्रेषु तद्भवति, तदा अहं विवरणं करिष्यामि। मासस्य द्विरधीते इत्यादि प्रयोगः अस्ति, अर्थात् मासे दिनद्वयं पठति इत्यर्थः। तर्हि तत्र षष्ठी विभक्ति भवति। तस्य उदाहरणं तु यदा वयम् अग्रे कालानुसारं वयं पठामः। इदानीम् एतत् पश्यामः, विषयं प्रकृतम् अनुसरामः। सप्ताहम् अधीते। सप्ताहम् अधीते अध्ययनक्रिया इत्यर्थः। अध्ययनक्रिया, तत्र अध्ययनक्रियया निरन्तरसंयोगः सप्ताहस्य। पूर्ण प्रतिदिनम् अध्ययनं करोति। अध्ययनक्रियया निरन्तरसंयोगः सप्ताहस्य। अतः सप्ताहात् प्रकृतसूत्रेण इत्युक्ते कालाध्वनोः अत्यन्तसंयोगे इति प्रकृतसूत्रं स्मरतु, नियमं स्मरतु। कालाध्वनोः अत्यन्तसंयोगे। अतः सप्ताहात् प्रकृतसूत्रेण द्वितीया विभक्ति भवति। इत्युक्ते सप्ताहे एकं दिनम् अपि अनपहाय पठति इत्यर्थः। एकमपि दिनम् अनपहाय पठति इति, प्रतिदिनं पठति इति आशयः। तर्हि अत्र क्रिया अस्ति। द्रव्य गुण क्रिया इति अस्ति। द्रव्यस्य अत्यन्तसंयोगः, गुणस्य अत्यन्तसंयोगः, कालस्य अत्यन्तसंयोगः, क्रियायाः अत्यन्तसंयोगः। तर्हि प्रथमम् उदाहरणं गुणस्य अत्यन्तसंयोगः, माङ्गल्यं। द्वितीयम् उदाहरणम् अधीते, अध्ययनक्रिया। तृतीयम् उदाहरणं द्रव्यं। तत्र किमस्ति? मासं गुडधानाः इति प्रयोगः। मासं गुडधानाः इत्यत्र भवन्तः पश्यन्तु, तत्र किमस्ति? गुडधानः इत्युक्ते गुडानाश्च गुडधानाः। धानाः इति जानीमः, किमस्ति? ग्रौण्ड् नट्स् इत्यादिकं भवति खलु, यत् फ्रैड् धानाः, भृष्टयवाः इत्युच्यन्ते, यवः वा यत्किमपि। तत्र गुडं स्थापयति। गुडं स्थापयित्वा यदा वयं तस्य निर्माणं कुर्मः तद् गुडधान इति। यदा इदानीन्तन आधुनिककाले चिक्की इत्यादिकं वयं वदामः, तत्र ग्रौण्ड् नट् अनन्तरं तत्र गुडं स्थापयित्वा यदा कैडबरीस् चाक्लेट् गुडधानाः भवन्ति इदानीन्तनकाले। धानाः इदानीं इदानीन्तनकाले तु कैडबरीस् इत्यादिकं तद् गुडधान इति वक्तव्यं भवति अस्माभिः, कारणं तत्रापि एवं धानाः भवन्ति, एतत् सर्वं भवति। अस्तु नाम धानाः भृष्टयवाः, गुडधानाः इति द्रव्यं। तर्हि द्रव्यभूतैः गुडधानैः निरन्तरं तत्र किं भवति? निरन्तरं संयोगः, तत्र निरन्तरसंयोगः मासस्य। कारणं तत्र प्रतिदिनं प्रतिदिनं गुडधानः भवति इति आशयः। तत्र एकदिनमपि तत्र न, मासे एकमपि दिनम् अनपहाय गुडधानाः सन्ति इत्यर्थः। तर्हि तत्रापि अत्यन्तसंयोगं दर्शयति इति। एतत् सर्वम्, एतद् उदाहरणत्रयं द्रव्य गुण अनन्तरं क्रिया, कालेन सह अत्यन्तसंयोगः, कालस्य अत्यन्तसंयोगः अत्र दर्शितः। इदानीं गुणस्य अत्यन्त क्षम्यतां, तत्र महती वृष्टिः। द्वितीयम् उदाहरणम् इतोपि वयं गच्छामः।
अध्व अत्यंत संयोगे उदाहरणानि अध्व अत्यन्तोगे उदाहरणानि भवन्ति। योजनं कुटिला न इति अस्ति। कुटिला नदी तदेतावत् दूरपर्यन्तं नदी वक्रतया गच्छति इति तस्य आशयः। पश्यतु, कौटिल्यं नाम गुणः, कौटिल्यं गुणः अस्ति, कौटिल्यं गुणः अस्ति। तर्हि तत्र तेन निरन्तरं संयोगः इत्युक्ते कुत्रापि नदी स्ट्रेट् नास्ति, सर्वत्र एव वक्रमार्गेण गच्छति इत्यर्थः। तेन निरन्तरं संयोगः योजनस्य शब्दः अध्ववाचक शब्दः तत्र एवमस्ति। पश्यतु, सूत्रे अध्व शब्देन अध्व इति शब्दः न अध्व परिणामं विवक्षितमस्ति। यदा सूत्रे अध्व इति शब्दः दत्तः तर्हि अध्व इति शब्देन अध्व शब्दस्य प्रयोगे द्वितीय इति अर्थः नास्ति। अध्व शब्दस्य प्रयोगेण तत् कालपरिमाणः विवक्षितः। तस्मादेव सूत्रे अध्व शब्देन अध्व परिमाणं विवक्षितम् इति उक्तम्। अध्व परिमाणं विवक्षितम्। अतः योजनात् द्वितीया भवति प्रकृतस्वेन। योजन इति शब्दः तस्मात् द्वितीया विभक्ति भवति प्रकृतसूत्रेण। तस्मात् दीर्घा च नदी योजनम् अभिव्याप्य अविच्छिन्नतया वक्रा इत्यर्थः। तस्य आशयः एवमस्ति। नदी दीर्घा अस्ति, दीर्घा नदी योजनपर्यन्तं कथमस्ति? अविच्छिन्नतया, कुत्रापि सरलतया न गच्छति, सर्वत्र वक्रमागच्छति इति तस्य कथनस्य आशयः। दीर्घा च नदी योजनम् अभिव्याप्य। द्वितीयम् उदाहरणं पश्यतु। तत्र एवमस्ति, योजनं पठति, योजनं पठति इति उदाहरणं। योजनं पठति इत्यत्र कथं भवति? योजनं पठति इत्यत्र कश्चन बालः सः किं करोति? कुत्रचित् गच्छति मार्गे, एवं निरन्तरं गच्छति, चलन्ति। यदि सः गमनकाले एकं पुस्तकं स्वीकृत्य एवमेवं तत्र पठन् गच्छति, अथवा कोऽपि यानेन गच्छति, याने उपविश्य पठन् अस्ति, सः योजनं गतवान्, तर्हि पठन् उपविश्य तादृशसन्दर्भे वदति योजनं क्रिया कदापि तत्र नैरन्तर्यम् अस्ति तत्र। अतः योजनात् द्वितीया कालाध्वनोः अत्यन्तसंयोगे प्रकृतसूत्रेण। तस्य आशयः कः अस्ति? कश्चित् गच्छन् योजनम् अभिव्याप्य निरन्तरं पठति इत्यर्थः। योजनम् अभिव्याप्य निरन्तरं पठति इति तस्य आशयः। स्पष्टः अस्ति। अर्थात् सः कदापि पुस्तकं हस्तात् अधः न स्थापयति एतावत् दूरपर्यन्तम् इति। तृतीयः द्रव्यं। द्रव्यस्य उदाहरणं यदा अध्व शब्दः अनन्तरं द्रव्यम्, अध्व प्लस् द्रव्यं, तत्र किमस्ति? योजनं पर्वतः, योजनं पर्वतः इति उदाहरणं। योजनं पर्वतः इत्यत्र द्रव्यमस्ति। पश्यतु, पर्वतः द्रव्यं। तर्हि प्रथमम् उदाहरणं गुणवाचकशब्दः, द्वितीयम् उदाहरणं क्रियावाचकशब्दः, तृतीयम् उदाहरणं द्रव्यवाचकशब्दः। अर्थात् किं भवति तत्र? अध्वपरिमाणकशब्देन सह गुणस्य सम्बन्धः अत्यन्तसंयोगः, अध्वपरिमाणशब्देन सह क्रियायाः अत्यन्तसंयोगः, अध्वपरिमाणशब्देन सह द्रव्यस्य अत्यन्तसंयोगः। तर्हि द्रव्यभूतेन पर्वतेन निरन्तरसंयोगः योजनस्य, निरन्तरसंयोगः योजनस्य इति तत्र एवं भवति। किम्? अतः योजनात् द्वितीया प्रकृतसूत्रेण
इति तत्र उक्तमस्ति। योजनं नाम अभिव्याप्य अथवा अविच्छिन्नतया तिष्ठति इति। तत्र अविच्छिन्नतया पर्वतः राजते इत्यर्थः। अर्थात् योजनं तावत् पर्वतः अस्ति, तत्र कुत्रापि ब्रेक् नास्ति, एवमस्ति। अर्थात् पर्वतस्य एवं तावत् दूरपर्यन्तं पर्वतः तत्र विद्यते इति तस्य कथनस्य आशयः। कुत्रापि पर्वतं नास्ति इति न इति तस्य आशयः। अर्थात् नैरन्तर्यं दर्शयति। तर्हि एतत् अत्र उपपदविभक्ति अस्ति। अत्र सर्वत्र द्वितीयाविभक्तेः कारकत्वम् अत्र नास्ति। यदा कर्मसंज्ञा वा कर्मसंज्ञानन्तरं तत्र कर्मणि द्वितीया वा इति किमपि अत्र नास्ति। उपपदविभक्तीनां तथा स्वभावः। तत्र केवलं समीपे यः शब्दः भवति तस्य आधारेण तत्र विभक्तयः भवन्ति इति तस्य आशयः। इत्युक्ते परिगणितानां पदानां यः अर्थः तेन अर्थेन अन्वितार्थस्य वाचकात् प्रवृत्तमाना विभक्ति उपपदविभक्ति इति अस्ति। तत्र तदर्थान्वितार्थवाचकात् विभक्ति इति भवताम् हस्ते तद् द्वितीया विभक्ति कारकपुस्तके तत्र द्वितीया विभक्ति इति यः पुटः भवति तस्य अधः एका टिप्पणी अस्ति। कदाचित् भवताम् हस्ते तत् पुस्तकमस्ति चेत् भवन्तः द्रष्टुं शक्नुवन्ति। एका टिप्पणी अस्ति, कदाचित् न दृष्टवन्तः इति मन्ये। तत्र टिप्पण्याम् इदानीं मया उक्तं प्रतिपादितवाक्यं तत्र लिखितमस्ति। परिगणितानां पदानां यः अर्थः तेन अर्थेन अन्वितार्थस्य वाचकात् प्रवृत्तमाना विभक्तिः उपपदविभक्तिः इति। तस्य कृते अपरः कश्चन शब्दः अस्ति तदर्थान्वितार्थवाचकात् विभक्ति। अर्थात् तत्र सम्बन्धः अर्थेन सह। यदा मार्गम् उभयतः वृक्षाः इत्यादि तद् उदाहरणानि वयम् इदानीं यत् पठितवन्तः तदपि तस्य उदाहरणमेव अस्ति। एतद् उपपदविभक्तेः प्रथमम् उदाहरणम् अस्ति। इदानीं तत्र एकं सूत्रमस्ति। एतदस्ति अन्तरान्तरेण युक्ते इति अस्ति सूत्रम्। अन्तरान्तरेण युक्ते इति एकं सूत्रमस्ति। तदपि उपपदविभक्तिविधायकं सूत्रमस्ति। एतद्वयं पश्यामः। तत्र इदानीं पश्यतु, अत्र उदाहरणवाक्यद्वयं तत्र दत्तमस्ति। अन्तरा त्वां मां हरिः। अन्तरेण हरिं न सुखम् इति वाक्यद्वयं। तत्र अव्ययद्वयमस्ति। अन्तरा इत्यपि अव्ययमस्ति, अनन्तरम् अन्तरेण इत्यपि अव्ययमस्ति। तत्र अन्तरा इति अन्तरेण इति। अन्तरा इत्युक्ते मध्ये इत्यर्थः। त्वां माम् अन्तरा हरिः, भवतः मम च मध्ये हरिः अस्ति इति तस्य आशयः। तत्र तव च मम च मध्ये इत्यर्थः भवति तस्य। तत्र पश्यतु, उभयोः शब्दयोः प्रयोगे अपि अन्तरा इत्यस्य प्रयोगे अनन्तरम् अन्तरेण इति शब्दस्य प्रयोगे च उपपदविभक्ति तत्र द्वितीया भवति। यः तेन सह सम्बन्धितः शब्दः अस्ति तस्मात् द्वितीया विभक्ति भवति। अन्तरान्तरेण युक्ते इति सूत्रमस्ति। तत्र अन्तरान्तरेण युक्ते इति सूत्रं तदेव अहं पूर्वं तत्र दर्शितवान्। एतत् सूत्रमिति तत्र द्वितीया स्वर्यते। अन्तरान्तरेण शब्दौ निपातौ साहचर्यात् गृह्यते, आभ्यां योगे द्वितीया विभक्ति भवति। तत्र शब्दद्वयमपि निपातः इत्युक्ते अव्ययशब्दः तदेव तत्र इदानीम् अग्रे वयं तत् पश्यामः।
तत्र पश्यतु, अन्तरा इति आकारान्तम् अव्ययम्। अन्तरा इत्युक्ते मध्ये इत्यर्थः। अन्तरेण इत्यपि तत्र अव्ययम्। तत्र अन्तरेण इत्युक्ते वर्जयित्वा इत्यर्थः। वर्जयित्वा इति तस्य आशयः। तर्हि अन्तरेण वर्जयित्वा अनयोः अव्यययोः योगे द्वितीया भवति इति सूत्रस्य फलितार्थः। एवं सूत्रस्य फलितार्थः भवति। अर्थात् किं किं भवति तत्र अन्तरा इति शब्दस्य योगे, अनन्तरम् अन्तरेण इति शब्दस्य योगे च द्वितीया विभक्ति भवति इति सूत्रस्य फलितार्थः। सूत्रं स्मरतु, अन्तरान्तरेण युक्ते इति नियमः। पूर्वसूत्रमासीत् कालाध्वनोः अत्यन्तसंयोगे इति। द्वितीयं सूत्रम् अन्तरान्तरेण युक्ते इति। तत्र उदाहरणम्, अन्तरा त्वां मां हरिः इति उदाहरणं। तस्य कथं समन्वयः भवति इति तत्र अस्ति। तत्र अन्तरा इत्यस्य योगः त्वाम् इति च पदवाच्यस्य। कारणं तत्र योगः तस्य त्वाम् इति पदवाच्यस्य अर्थेन सह पदार्थेन, पदवाच्यस्य इत्युक्ते वाच्यं नाम अर्थः, वाचकः नाम शब्दः इति चिन्तयतु। कुत्रचित् व्याकरणशास्त्रे वाच्यम् इत्युक्ते अर्थः, वाचकः नाम शब्दः। तर्हि तदेव वाचकसम्बन्धः इत्युच्यते। वाच्यवाचकसम्बन्धः इत्युक्ते पदार्थसम्बन्धः। वाच्यवाचकसम्बन्धः इत्युक्ते शब्दार्थसम्बन्धः। शब्दः अर्थः, वाचकः वाच्यम् इति अस्ति। तर्हि तत्र पश्यामः, त्वाम् इति माम् इति च पदवाच्यस्य। अतः त्वां माम् इत्यत्र द्वितीया श्रूयते। उभयत्रापि तत्र द्वितीया तत्र श्रूयते। सा च किं भवति, सा च द्वितीया श्रूयते। सा च द्वितीया प्रकृतसूत्रेण। प्रकृतसूत्रेण इत्युक्ते अन्तरान्तरेण युक्ते इति सूत्रेण तत्र द्वितीया विभक्ति भवति। आशयः कः? तत्र तव च मम च मध्ये हरिः इति तस्य आशयः। अर्थात् अन्तरा त्वां मां हरिः इत्युक्ते तव च मम च मध्ये हरिः इति तत्र अन्तरा शब्दस्य मध्ये इत्यर्थः। अन्तरेण हरिं न सुखम्। अन्तरेण हरिं न सुखम् इति अन्तरेण इत्यस्य विना इत्यर्थे प्रयुज्यते। वर्जयित्वा इत्यर्थः। अन्तरेण इत्यस्य योगः हरेः। अतः हरिशब्दः द्वितीया प्रकृतसूत्रेण। हरिं विना सुखं नास्ति इत्यर्थः। हरिं विना सुखं नास्ति। अन्तरेण हरिं न सुखम् इत्युक्ते हरिं विना सुखं नास्ति इति तत्र तस्य आशयः। तत्रापि हरिशब्दस्य तत्र अन्तरेण इति शब्देन सह सम्बन्धः। तस्मात् तत्र द्वितीया विभक्ति इति। अन्तरेण इति उपपदम्। उपपदम् इत्युक्ते समीपे, समीपे पदमस्ति इति कारणेन उपशब्दस्य उप समीपे इत्यर्थः। उपपदम् अर्थात् समीपे यत् पदमस्ति तस्य आधारेण यद् विभक्ति परिवर्तनं भवति, विभक्ति निर्णयः भवति, उपपदविभक्ति इति। इदानीम् अपरं किञ्चिदस्ति, पश्यतु। तत्र केचन अन्ये शब्दाः सन्ति, तेषां प्रयोगे अपि द्वितीया विभक्ति भवति, उपपदविभक्ति इति भवति। के शब्दाः भवन्ति तत्र सन्ति, तत्र कानिचन उदाहरणानि दत्तानि सन्ति। पश्यतु, मार्गम् उभयतः वृक्षाः सन्ति। भवन्तः जानन्ति एतत्, न जानन्ति इति किमपि न, सर्वे जानन्ति। सर्वतः अध्यापकं शिष्याः सन्ति। माधव महोदय, भवान् किमपि प्रष्टुम् इच्छति? आं महोदय, तर्हि अत्र अन्तरेण इति अर्थे अपि यः शब्दः भवति तस्य
कृते अपि द्वितीया न, भवितुम् अर्हति खलु? न, न, अत्र न, विना इति न। अन्तरेण इति विना इति भिन्नः शब्दः, तस्य न। व्याकरणनियमः अपि भिन्नः अस्ति। अस्तु विना इत्यस्य तत्र कथं भवति विभक्ति इति, विना इत्यपि उपपदविभक्तिः अस्ति, परन्तु एतेन सह तत्र सम्बन्धः नास्ति। नास्ति वा? एतत् केवलम् अत्र अर्थः विवक्षितः नास्ति, अत्र शब्दविवक्षा अस्ति। अन्तरा इति शब्दः विवक्षितः, अन्तरेण इति शब्दः विवक्षितः, न तु अन्तरेण इत्यर्थे वर्तमानाः सर्वे शब्दाः। अत्र तथा नास्ति। तर्हि भवान् पृच्छेत् विना इत्यत्र एवम् अस्ति खलु इति। विना इत्यस्य भिन्नः नियमः अस्ति, तद् वयम् अग्रे पश्यामः। विना इत्यस्य, विना इति केवलं द्वितीया नास्ति, विना इत्यत्र तृतीया विभक्तिरपि भवति, अनन्तरं पञ्चमी विभक्ति अपि भवति। विना इत्यस्य किञ्चित् भिन्नः नियमः। तत्र अत्र शब्दाः एव, अत्र शब्दाः एव, अर्थः नास्ति। मार्गम् उभयतः, मार्गम् उभयतः, तत्र मार्गम् उभयतः किं भवति? वृक्षाः सन्ति, सर्वतः अध्यापकं शिष्याः सन्ति। ग्रणदोषः जातः तत्र कश्चन कदाचित् धिक् इति अस्ति, तत्र क्षम्यताम्, धिक् इति अस्ति तत्र। धिक् किम् अस्ति तत्र? धिक् अनृतवादिन्, यः असत्यं कथयति सः अनृतवादी अस्ति। धिक् अनृतवादिनम् इति अस्ति। उपर्युपरि भूमिं विमानानि डयन्ते, अधो अधो भूमिं जलं भवति इत्यादि उदाहरणानि तत्र दत्तानि सन्ति। अत्र उभयतः, सर्वतः, धिक्, उपर्युपरि, अधो अधः, एतावन्तः शब्दाः सन्ति। एतेषां योगे अपि द्वितीया भवति। उभयतः इत्यस्य योगे द्वितीया, सर्वतः चतुर्षु भागेषु इत्यर्थः। पश्यामः वयं तत्र पश्यतु, एतस्य एकं वार्तिकमस्ति, एतस्य कृते सूत्रं नास्ति, सूत्रं नास्ति। तत्र उभसर्वतसो कार्या दिगुपर्यादिषु त्रिषु द्वितीया आम्रीडितान्तेषु तदो अन्यत्रापि दृश्यते इति अस्ति। तत्र एवं नियम, उभयतः, सर्वतः, धिक्, उपर्यादिषु त्रिषु इति, उपर्युपरि, अध्यधि, अनन्तरम् अधोधः। पश्यतु, उभयतः, सर्वतः, धिक्, उपर्युपरि, अध्यधि, अधो अधः इत्येतैः योगे द्वितीया स्यात् इति वार्तिकस्य मथितः अर्थः। तत्र द्वितीया भवति आम्रेडितान्तेषु इत्युक्ते यत्र द्वित्वं भवति तदेव आम्रेडितम् इत्युच्यते। व्याकरणशास्त्रे आम्रेडितम् इति एका संज्ञा अस्ति। व्याकरणशास्त्रस्य काचित् एका संज्ञा अस्ति। किमस्ति? आम्रेडितम् इति अस्ति। अत्र कुत्रचित् शास्त्रे एवम् आम्रेडितम् इति शब्दः अस्ति, तस्य परम् इति। अस्तु, तदिदानीम् आम्रेडितम् इति तत्र शास्त्रे एका संज्ञा अस्ति, यत्र द्वित्वं भवति तस्य परं यत् भवति तस्य आम्रेडितम् इति संज्ञा भवति। तावदेव इदानीम् अवगन्तव्यं। तत्र तर्हि आम्रेडितान्त इत्युच्यते। तत्र एवं किं वदति? उभयतः, सर्वतः, धिक्, उपर्युपरि, अध्यति, अनन्तरं पुनः अधोधः इत्येतैः योगे द्वितीया स्यात् इति सामान्यः अर्थः। परन्तु आचार्यः ततो अन्यत्रापि दृश्यते इति एकं वाक्यं तत्र उक्तवान्। कुत्रचित् एतद् विहाय अपि अस्ति। तस्य किं किम् अस्ति इति वयम् अग्रे पश्यामः। महोदय, धिक् इत्युक्ते? अग्रे वदामि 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 प्रत्येकं शब्दस्य विवरणं करिष्यामि।
मार्गम उभयतः वृक्षाः, मार्गम उभयतः वृक्षाः। पश्यतु, उभयतः इत्यनेन योगः मार्गस्य, अतः मार्गात् द्वितीया प्रकृतवार्तिकेन, वार्तिकमस्ति एतत्, उभः सर्वतसो कार्य इति वार्तिकेन अत्र द्वितीया भवति, मार्गस्य पार्श्वद्वयेपि वृक्षाः इत्यर्थः। द्वितीयम् अस्ति उदाहरणं, तत्र किमस्ति, सर्वतः अध्यापकं शिष्याः सन्ति। सर्वतः इत्यनेन योगः अध्यापकस्य, अतः अध्यापकम् इति तत्र किं भवति, अध्यापकात् द्वितीया विभक्ति भवति प्रकृतवार्तिकेन। अध्यापकस्य सर्वेषु पार्श्वेषु शिष्याः स्थिताः इति तस्य आशयः। अध्यापकस्य सर्वेषु पार्श्वेषु शिष्याः स्थिताः इति तस्य कथनस्य आशयः। कश्चन प्रश्नः अत्र दृश्यते, अभितः, तद् भिन्नमस्ति महोदय, अग्रे वयं वदामः। अभितः परितः समयाः निकषाः प्रतियोगेऽपि इति तद् भिन्नमस्ति। तत्र अग्रिमं धिक् इति भवता प्रश्नः, तस्य उत्तरमस्ति एतत्, धिक् अनृतवादिनम् इति अस्ति। धिक् अनृतवादिनम् इत्युक्ते तत्र निन्द्यः, धिक् इति एकः शब्दः कस्यचित् निन्दार्थं तस्य प्रयोगः क्रियते। धिङ् मूर्ख, मूर्खः निन्द्यः इत्यर्थः, धिङ् मूर्ख। धिक् इति शब्दः निन्दार्थे भवति। हा धिक् इत्यादि प्रयोगः अस्ति, इत्युक्ते निन्दनीयं कार्यं यत्किमपि दृश्यते तर्हि वदति, नाटकेषु, संस्कृतनाटकेषु सर्वमस्ति हा धिक् इति। धिक् इत्यस्य आशयः तत्र निन्द्यः इत्यर्थः। तर्हि धिक् इत्यनेन योगः अनृतवादिनः, अनृतवादी असत्यं कथयति, असत्यभाषी, तर्हि सस्य निन्दां करोति, तत्र धिक् अनृतवादिनम् इति। अतः अनृतवादिनः द्वितीया प्रकृतवार्तिकेन। अनृतवादी निन्द्यः इत्यर्थः। धिङ्मूर्ख इत्यत्र तु निषिद्धाचरणम् इति अध्याहार्यम्, तत्र किञ्चित् भिन्नमस्ति। तत्र धिङ्मूर्खम् इति नास्ति, तत्र एक अध्याहार्यम् अस्ति। तत्र किमस्ति, धिङ्मूर्ख इत्यत्र तु निषिद्धाचरणम् इति धिङ्मूर्ख निषिद्धाचरणम् इति तद्वितीया भवति। अत्र तस्मादेव मूर्खशब्दात् द्वितीया नास्ति, तस्य सम्बन्धः केन सह, निषिद्धाचरणम् इति। अन्यथा बहुत्र वयं दृश्यामः धिङ्मूर्ख इति प्रयोगः अस्ति, परन्तु तत्र द्वितीया नास्ति। तर्हि किमर्थं द्वितीया नास्ति इति, तत्र वाक्यम् एवमस्ति, धिक् निषिद्धाचरणं, निषिद्ध आचरणस्य तत्र निन्दा प्रचलति। मूर्खस्य संबोधनं, मूर्ख धिक् निषिद्धाचरणम् इति, तत्र तस्मादेः मूर्ख निषिद्धाचरणं निन्द्यम् इत्यर्थः। तत्र धिक् इति शब्दस्य अन्वयः मूर्खशब्देन सह तथा नास्ति डायरेक्ट्, तस्य सम्बन्धः निषिद्धाचरणम् इत्यनेन सह अस्ति। तस्मात् तत्र द्वितीया भवति, मूर्खशब्दात् न भवति इति दर्शयितुम् आचार्यः तत्र एतानि वाक्यानि उक्तवान्। पश्यतु, धिङ्मूर्ख इत्यत्र तु निषिद्धाचरणम् इति अध्याहार्यम्, तदा मूर्ख धिक् निषिद्धाचरणम् इति वाक्यं सम्पद्यते। तत्र वाक्यम् एवं भवति, धिक् निषिद्धाचरणम् इति वाक्यं सम्पद्यते। धिक् इत्यनेन योगः निषिद्धाचरणस्य न तु मूर्खस्य, अतः निषिद्धाचरणात् द्वितीया। हे मूर्ख, निषिद्धाचरणं निन्द्यम् इत्यर्थः। अग्रे गच्छामः। अपरं तत्र अस्ति आम्रेडितान्तं, यत्र द्वित्वं भवति, तस्य परम् आम्रेडितम् इति अस्ति। उपरि उपरि विमानं, उपरि उपरि भूमिं विमानानि डयन्ते इति अस्ति। उपरि उपरि भूमिं विमानानि डयन्ते, तत्र पश्यतु, उपरि उपरि इत्यनेन योगः भूमेः, भूमेः इति शब्दस्य उपरि उपरि इति शब्देन सह योगः। अतः भूमेः द्वितीया प्रकृतवार्तिकेन उपसर्वतसो कार्य इति। उपरि उपरि इत्युक्ते तस्य आशयः कः? उपरि उपरि इत्युक्ते समीप ऊर्ध्वभागवृत्ति, भूमेः समीपे उपरि
विमानानि डयन्ते इति तस्य आशयः। इत्युक्ते अत्यन्तमुन्नते इति नास्ति, अत्यन्तमुन्नते इति नास्ति, अर्थात् किञ्चित् उपरि समीप ऊर्ध्वे ऊर्ध्वभागवृत्तिविमानानि डयन्ते इति। तत्र शून्याकाशे तु न भवन्ति, तत्र न, अर्थात् उपरि इत्यस्य तस्य आशयः अपि तत्र दत्तः अस्ति, भूमेः समीपे उपरि इति अस्ति, अर्थात् विमानानि डयन्ते इति अस्ति। अधो अथः भूमिं जलं भवति, अधो अथः इत्यनेन योगः भूमेः, अतः भूमेः इति द्वितीया प्रकृतवार्तिकेन, अर्थात् भूमेः अथः इत्येव आशयः, अधिकदूरे नास्ति इति। तत्रापि एवमस्ति, समानमस्ति। अधो अथ इति समीप अधस्तनभागवृत्ति, भूमेः समीपे अथः, एवं बहु अथः नास्ति, किञ्चित् अथः, भूमेः समीपे अथः जलं भवति इति तस्य आशयः। गृहम् अभितः, इदानीम् अन्य उदाहरणानि कानिचन, अन्य उदाहरणानि इदानीं तत्समाप्तं। गृहम् अभितः तृणानि सन्ति, गृहम् अभितः तृणानि सन्ति, विद्यालयं परितः छात्राः क्रीडन्ति, बुभुक्षितं न प्रतिभाति किञ्चित्, बुभुक्षितं न प्रतिभाति किञ्चित् इति अस्ति। तत्र अत्रापि एकं वार्तिकमस्ति। अभित परित समय निकषा हा प्रति योगे अपि, एतेषां शब्दानां योगे अपि द्वितीया विभक्ति भवति। वार्तिकमस्ति एतद् वार्तिकमस्ति। किम्? अभित परित समय निकषा हा प्रति, एतेषां योगे इत्येतेषां योगे द्वितीया स्यात् इति वार्तिकस्य अर्थः। के शब्दाः सन्ति? अभितः परितः समय निकषा हा प्रति, एतेषां शब्दानां योगे। ततो अन्यत्रापि दृश्यते इत्यस्यैव विवरणम् अनेन वार्तिकेन कृतम्। पूर्वतनवार्तिके ततो अन्यत्रापि दृश्यते इति उक्तमासीत्। स्मरन्ति खलु भवन्तः? अहम् उक्तवान् अग्रे वदामि इति। एतत् पश्यतु। पश्यतु, अत्र अस्ति ततो अन्यत्रापि दृश्यते, ततो अन्यत्रापि दृश्यते इति द्वितीय आम्रेडितान्तेषु ततो अन्यत्रापि दृश्यते। अन्यत्र कुत्रचिदपि एवमेवम् अस्ति। तर्हि अन्यत्र कुत्र इत्यस्य विवरणमस्ति एतद् वार्तिकम्। इदानीं यत् अस्माभिः दृष्टं वार्तिकं तस्य उदाहरणमस्ति, तस्य विवरणमस्ति। उदाहरणमपेक्षया विवरणम् तदेव। ततो अन्यत्रापि दृश्यते इत्यस्यैव विवरणम् अनेन वार्तिकेन कृतम् इति तत्र उक्तमस्ति। तर्हि तस्य एवं नियमः, अर्थात् के शब्दाः? अभितः परितः अनन्तरं समय निकषा हा प्रति योगेपि इति वार्तिकमस्ति तत्र। एतेन वार्तिकेन एवं भवति। ततो अन्यत्रापि। इदानीं समन्वयं कुर्मः। एतानि बहु सरल उदाहरणानि, भवन्तः सर्वे जानन्ति, अत्र मम बहु विवरणस्य आवश्यकता नास्ति। एतत् सर्वं सामान्यपरिचयः। गृहम् ये संस्कृतसम्भाषणशिबिरं प्रति गतवन्तः, वर्गं गतवन्तः, ते अपि जानन्ति एतत् सर्वं। गृहम् अभितः तृणानि सन्ति, अभितः इत्यनेन योगः गृहस्य, अतः गृहात् द्वितीया प्रकृतवार्तिकेन स्पष्टम्। विद्यालयं परितः छात्राः क्रीडन्ति, परितः इत्यनेन योगः विद्यालयस्य, अतः विद्यालय द्वितीया विभक्ति। सर्वत्र एतदेव वार्तिकम्। अभितः परितः समय निकषाः प्रतियोगे इति विद्यालयस्य सर्वेषु पार्श्वेषु छात्राः क्रीडन्ति इत्यर्थः स्पष्टम्। प्रति इत्यस्य अभितः परितः इति समय निकषा इति तत्र अस्ति, तदग्रे वदति। प्रति इत्यस्य अस्ति। बुभुक्षितं न प्रति भाति किंचित् इति अस्ति। यस्य बुभुक्षा भवति सः किमपि अवगन्तुं न स्फुरति, किमपि न स्फुरति। यस्य बुभुक्षा भवति तस्य बुद्धौ किमपि न स्फुरति इत्याशयः। बुभुक्षितं न प्रति भाति किंचित् इति, किमपि न भाति,
प्रति इत्यनेन योगः कस्य बुभुक्षितस्य प्रति इत्यनस्य बुभुक्षितस्य अतः बुभुक्षितः द्वितीया बुभुक्षितस्य किञ्चिदपि न स्फुरति इत्यर्थः एतत् पश्यतु समया निकषा अनन्तरं हा कृष्णा भक्तम् इति उदाहरणत्रयं तत्र समया निकषा इत्यस्य तत्र समीपे इत्यर्थः समया शब्दस्यापि समीपार्थकः शब्दः अव्ययम् निकषा इत्यपि समीपार्थकम् अव्ययम् इत्युक्ते ग्रामं समया इत्युक्ते ग्रामस्य समीपम् निकषा लङ्काम् इत्युक्ते लङ्कायाः समीपम् इत्यर्थः तत्र पश्यतु अस्यैव वार्तिकस्य उदाहरणानि ग्रामस्य समीपे लङ्कायाः समीपे इति तस्य आशयः अर्थः इति आद्ययोः द्वयोः वाक्ययोः अर्थः हा कृष्ण अभक्तम् कृष्ण अभक्तः शोच्यः इति तृतीयस्य वाक्यस्य अर्थः अर्थात् तस्य कृष्णस्य भक्तः एव नास्ति तर्हि तस्य विषये शोकः कर्तव्यः तस्य विषये दुःखम् अनुभोक्तव्यं किं वक्तुं शक्नुमः इति तस्य आशयः हा कृष्णाभक्तम् इति अस्ति हा कृष्णाभक्तम् इति विलापः अरे तस्य उपरि तस्य कृष्णस्य उपरि भक्तिरेव नास्ति तर्हि तस्य का गतिः भवेत् इति तस्य कथनस्य आशयः हा कृष्णाभक्तम् इति महोदय तत्र मुद्रणदोषमस्ति वा कुत्र कस्मिन् पदे महोदय हा कृष्ण भक्तम् अस्ति तत्र महोदय कृष्णा भक्तं नास्ति सत्यं परन्तु अधः यत्र अस्ति तत्र तु अस्ति सम्यक् अहं करेक्शन् कृत्वा स्थापयामि पुस्तके अपि नास्ति महोदय नास्ति वा दोषः मुद्रणदोषः तत्र किं कृष्णाभक्तः कृष्णस्य अभक्तः कृष्णाभक्तः इति कृष्णे यस्य भक्तिः नास्ति तस्य विषये प्रतिपादयति कृष्णभक्तः अस्ति चेत् हा इति न भवति खलु कृष्णभक्तः अस्ति चेत् उत्तरं सुन्दरमित्येव उत्तममित्येव भवति हा कृष्णभक्तमिति तत्र शोच्यतां दर्शयति अत्र यदा वयं दृष्टवन्तः कारकद्वितीया तदनन्तरम् उपपदद्वितीया तदनन्तरं कर्मप्रवचनीयद्वितीया इति वयं दृष्टवन्तः तत्र काचित् संज्ञा अस्ति कर्मप्रवचनीयः इति काचित् संज्ञा अस्ति तत्र पश्यतु कर्मप्रवचनीयो नाम काचन संज्ञा अस्ति केषां शब्दानां भिन्न भिन्न अर्थेषु एतेभ्यः शब्देभ्यः अव्ययेभ्यः अथवा निपातेभ्यः कर्मप्रवचनीय संज्ञा भवति कर्मप्रवचनीय इति एका टेक्निकल् यदा वृद्धि गुणः इतिवत् पाणिनेः एका संज्ञा अस्ति कर्मप्रवचनीय इति तत्र अनु उप प्रति परि अभि अधि सु अति अनन्तरं पुनः अपि अप आङ् इत्येतेषां प्रादीनां तत्र किं भवति विशेषार्थे कर्मप्रवचनीय संज्ञा भवति विशेषार्थः भवति तत्र कर्मप्रवचनीय संज्ञा इति भवति तत्र भवन्तः एतद् एकक्षणं कर्मप्रवचनीय यदि तत्र द्रष्टुं शक्यते अहं दर्शयामि एतदेव तत्र कर्मप्रवचनीयाः इति अस्ति अत्र तत्र पश्यतु एतत् सूत्रमस्ति कर्मप्रवचनीयाः इति कर्मप्रवचनीययुक्ते द्वितीया इति नियमः अस्ति कर्मप्रवचनः इति एकं सूत्रं तत्र पश्यतु तत्र संज्ञासूत्रमस्ति कर्मप्रवचनीयाः इति अधिकारः अस्ति तत्र केषां कर्मप्रवचनीयत्वं भवति तद् सन्दर्भानुसारम् आचार्यः तत्र प्रतिपादितवान् अस्ति यदा वयम् अत्र गच्छामः तर्हि अहं भवन्तं तदपि दर्शयामि एतत् पश्यतु अत्र सिद्धान्तकौमुद्याः अस्मिन् भागे पश्यतु एतत् सर्वम् अपि
अपि इति शब्दस्य कर्मप्रयोजनीयसंज्ञा कस्मिन् कस्मिन् पदार्थ संभावना अन्वसर्ग गर्हा समुच्चयेषु अति इत्यस्य कर्मप्रयोजनीयसंज्ञा सु इत्यस्य कर्मप्रयोजनीय एतत् सर्वं कर्मप्रयोजनीयसंज्ञा विधायकानि सूत्राणि सन्ति। एतत् सर्वम् आम् यदा कदाचित् भवन्तः यदा कदाचित् पश्यन्ति सिद्धान्तकौमुदी अन्यथा तु मम सिद्धान्तकौमुदी वर्गः इदानीं प्रचलति सोमवासरतः शुक्रवासरपर्यन्तम् अपि एतत् सर्वं चर्चा भवति। कारणम् अत्र एतम् एकैकं सूत्रं स्वीकृत्य चर्चार्थं समयः अस्माकं नास्ति। पश्यतु इतः आरभते सिद्धकौमुद्यां कारकप्रकरणे कर्मप्रवचनीयाः इति एकः अधिकारः अस्ति। इतः आरभ्य अग्रे अग्रे तत्र तानि सूत्राणि कर्मप्रवचनीय संज्ञाविधायकानि प्राग्रीश्वरात् निपाताः इति सूत्रपर्यन्तं तत्र एवं भवति। पश्यतु प्राग्रीश्वरात् निपातितं भवति। तर्हि अनुशब्दस्य अनु इत्यस्य कर्मप्रवचनीय संज्ञा अस्ति। एकैकस्य शब्दस्य अव्ययानाम् एकैक अर्थे तत्र संज्ञा भवति इति तस्य आशयः। एवमस्ति। अन्यथा सर्वेषाम् एवं कामन् सर्वनामस एतत् कर्मप्रवचनीय संज्ञा इति नास्ति। विशेष अर्थे कर्मप्रवचनीय संज्ञा भवति, यदा लक्षणार्थे भवति। तद् इदानीं वयम् अग्रे पश्यामः। कानिचन उदाहरणानि एव दत्तानि सन्ति, परन्तु तद् अस्माभिः शास्त्रे तु किञ्चित् अधिकं विवरणं तस्मिन् विषये अस्ति। परन्तु वयम् इदानीं सामान्यम् एतावदेव वयं पश्यामः। तत्र पश्यतु कर्मप्रवचनीय संज्ञा अत्र किं किम् उक्तमस्ति इति वयं पश्यामः। पश्यतु एतेभ्यः वर्जनार्थे अप अनन्तरं परि एतयोः द्वयोः अव्ययोः निपातयोः वर्जनार्थे कर्मप्रवचनीय संज्ञा अस्ति। प्रतिनिधि प्रतिदानं प्रतिनिधि इति एकस्य स्थाने अपरः इति प्रतिनिधि यदा वयं वदामः रेप्रेसेंटेटिव् इत्यादि तदर्थे प्रतिनिधि इत्यर्थे। अनन्तरं प्रतिदानं प्रतिदानम् इत्युक्ते एकस्य यदा पुरातन बार्टर् सिस्टम् इव यदा कश्चन माषः ददाति अपरः सर्षपं ददाति इति तस्य स्थाने, अथवा पञ्च अजान् ददातु एक गौ आनयतु इति तथा यदा तादृश सिस्टम् तत्र प्रतिदानम् इत्युच्यते। तत् प्रतिदानं तादृश प्रतिनिध्यर्थे प्रतिदानार्थे प्रतिशब्दस्य कर्मप्रवचनीय संज्ञा अस्ति। मर्यादा अनन्तरम् अभिविधि इति द्वयमस्ति। तस्मिन् अर्थे आङ् इत्यनेन योगे इत्येतैः तर्हि एतत् इत्येतैः योगैः तत्र किं भवति, तत्र पञ्चमी विभक्ति भवति। अर्थात् एते सर्वे कर्मप्रवचनीयाः। तर्हि सर्वेभ्यः सर्वकर्मप्रवचनीय योगे द्वितीया इति नास्ति। पश्यतु अत्र अप परि कस्मिन् अर्थे वर्जनार्थे प्रति प्रतिनिधि प्रतिदानार्थे आङ् मर्यादा अभिविद्यार्थे पंचमी कर्मप्रवचनीय संज्ञा तत्र पंचमी विभक्ति भवति। उदाहरणम् आमुक्तेः संसारः मुक्तिपर्यन्तं मर्यादा एतत् सर्वं पंचमी विभक्ति सम्पन्नकाले इतोपि विस्तरेण पठामः। तत्र आङ् इत्येतैः सह योगे पंचमी भवति। यदा उदाहरणम् आमुक्तेः संसारः इति पंचमी, अर्थात् एतं भिन्न भिन्न उदाहरणानि सन्ति, तद् वयं तत्र पठामः। पश्यतु अनु अभि क्षम्यताम् उपरि अस्ति ईश्वरार्थे अधि इति, अधिकार्थे उप इत्येताभ्यां योगे सप्तमी भवति। एकम् उदाहरणं दत्तमस्ति अधि भुवि रामः इत्युक्ते रामः भुवनस्य ईश्वरः इति तत्र अर्थः। ईश्वरार्थे अधि इति तत्र ईश्वरार्थे अस्ति, तस्मात् भुवि इति सप्तमी विभक्ति तत्र अस्ति। भुवि इति सप्तमी। पूर्व उदाहरणे आ इति मर्यादार्थे अस्ति, तस्मात् मुक्तेः इति पंचमी। अनु अभि सु अति अपि लक्षणादि अर्थेषु तत् कस्मिन् अर्थे इति वयम् अग्रे पश्यामः। लक्षणादिषु अर्थेषु तत्र किं भवति, प्रति परि हीनार्थे च उप इत्येतैः
तत्र किं भवति योगे द्वितीया भवति इति उक्तम्। द्वित्रि उदाहरणानि तत्र दत्तानि सन्ति। कर्म प्रवचनीय द्वितीया इति उपपद विशेषः एषः। एषः उपपद विशेषः अर्थात कर्म प्रवचने मध्ये एकया दृष्ट्या उपपदमेव अस्ति। समीपे शब्दः भवति इति तेन कारणेन वृक्षं प्रति विद्योतते विद्युत्। अत्र प्रति इति शब्दः लक्षणार्थे अस्ति। पश्यतु, लक्षण इत्थंभूत आख्यान भाग वीप्सासु प्रति परि अनवः इति। प्रति परि अनु एतेषां त्रयाणां केषु केषु अर्थेषु लक्षण इत्थंभूत आख्यान भाग वीप्सा एतेषु अर्थेषु तत्र एवं किं भवति प्रत्यादयः कर्मप्रवचनीयाः भवन्ति। उक्तसंज्ञाः इत्युक्ते कर्मप्रवचनीयाः, उक्तसंज्ञाः इत्युक्ते प्रत्यादयः उक्तसंज्ञाः इति उक्तं। सिद्धान्तकौमुद्याः वाक्यं तथैव तत्र स्वीकृतम्। उक्तसंज्ञा इत्युक्ते कर्मप्रवचनीयसंज्ञा इति अर्थः स्वीकरणीयः। लक्षणं नाम ज्ञापकं, यत्किमपि ज्ञापयति बोधयति। इत्थंभूताख्यानं नाम कञ्चित् प्रकारं प्राप्तस्य उपपादकम्। उदाहरणम् अग्रे भवति, तत्र सिद्धान्तकौमुद्याम् अस्ति, अत्र तु नास्ति। अत्र केवलम् एकमेव उदाहरणं दत्तमस्ति, तस्मात् भवतां पुरतः सिद्धान्तकौमुदी एव। भागः नाम तत्र किमस्ति, इत्थंभूताख्यानं कञ्चित् प्रकारं प्राप्तस्य उपपादकं। भागः नाम स्वीकार्यः अंशः। वीप्सा नाम कास्येन सम्बद्धुमिच्छा, पूर्णतः सम्बद्धुमिच्छा। तदनन्तरं पुनः येषु अर्थेषु प्रति पारि अनु इत्येते त्रयः कर्मप्रवचनीयसंज्ञां प्राप्नुवन्ति इति सूत्रस्य फलितार्थः। अत्र सर्वेषामपि शब्दानां विवरणम् अहं न कृतवान्, अहं जानामि, परन्तु तत्र तदर्थं भवन्तः सिद्धान्तकौमुदी वर्गः अपेक्षितः, तत्र प्रतिपादयन् अस्मि अहम्। वृक्षं प्रति विद्योतते विद्युत् इति एकम् उदाहरणं तत्र दत्तमस्ति। प्रति इत्यस्य प्रति इत्यर्थः लक्षणार्थद्योतकः। अतः कर्मप्रवचनीयसंज्ञा प्रकृतसूत्रेण तत्र भवति। प्रकृतसूत्रेण प्रति इत्यनेन योगः वृक्षस्य, वृक्षशब्दस्य विप्रति इति द्वयोः शब्दास्य अर्थः। तत्र किमस्ति इत्युक्ते तत्र आशयः एषः अस्ति, कुत्रचित् दूरे अंधकारे कश्चन वृक्षः अस्ति, तर्हि विद्युत् भवति चेत् दूरतः तद् वृक्षं वयं द्रष्टुं शक्नुमः। रैट्? यदा विद्युत् भवति रात्रौ, विद्युत् इति सौदामिनी लैट्निंग, तर्हि यदा भवति तत्र दूरे किमपि अस्ति चेदपि ईषत् क्षणपर्यन्तं वयं तद् द्रष्टुं शक्नुमः, यदा दूरे दूरे किमपि दृश्यते इति। तदेव तस्य वाक्यस्य आशयः। तदेव वृक्षं प्रति विद्योतते विद्युत् इति अस्ति। वृक्षं प्रति विद्योतते, किं विद्योतते? विद्युत्। प्रति इत्यस्य अन्वयः सम्बन्धः केन शब्देन सह? वृक्ष इत्यनेन सह। तद् लक्षणं दर्शयति, तत्र लक्षयति, ज्ञापयति, ज्ञापकमस्ति। अतः वृक्षशब्दात् द्वितीया कर्मप्रवचनीय युक्ते द्वितीया इति तत्र वृक्षेण लक्ष्यमाणा विद्युत् इत्यर्थः। तत्र विद्युत् मध्ये मध्ये वृक्षः दृश्यते, लाइट, तर्हि तस्मात् वयं किम् अवगन्तुं शक्नुमः? अरे तत्र विद्युत् प्रचलति इति वयम् अवगन्तुं शक्नुमः। तदेव वृक्षेण लक्ष्यमाणा विद्युत् विद्योतते। वृक्षेण तद् वयम् अवगन्तुं शक्नुमः। दूरे वृक्षः मध्ये दृश्यते, पुनः न दृश्यते, दृश्यते पुनः न दृश्यते, तर्हि तस्य आशयः तत्र विद्युत् चलति। तस्मिन् समये यदा विद्युत् आयाति तदा वयं वृक्षं द्रष्टुं शक्नुमः। विद्युत् नास्ति, तदा नास्ति। तदेव वृक्षेण लक्ष्यमाणा विद्युत् विद्योतते इति अर्थः सम्पन्नः भवति वाक्यस्य। प्रकाशितेन वृक्षेण विद्युज्ञानात्, प्रकाशितेन वृक्षेण, वृक्षस्य उपरि प्रकाशः भवति, वृक्षः दृश्यते, प्रकाशितेन वृक्षेण विद्युज्ञानात् अत्र वृक्षः लक्षणम् इति ज्ञेयम्। तत्र वृक्षः तत्र लक्षणं भवति। तत् प्रति इत्येषः द्योतयति। तर्हि तद् लक्षणत्वं केन शब्देन? प्रति इत्यनेन शब्देन तद्योत्यते।
तदर्थमेव प्रति इति शब्दस्य प्रयोगः अत्र। इदं ज्ञेयं किं कर्मप्रवचनीयसम्बन्धानि बहूनि उदाहरणानि सन्ति। तत्पूर्वमेव अहम् उक्तवान् तेषां प्रयोगाणां वैरल्यात् तत्र किमस्ति अत्र न विवृतानि। सिद्धान्तकौमुदीतः तानि ज्ञातव्यानि तदेव अहं पूर्वम् उक्तवान्। कारणं तस्य विवरणम् एवं वक्तुं न शक्यते। तत्र सिद्धान्तकौमुदी प्रकरणानुसारं तद्भवति। सिद्धान्तकौमुदीतः तानि ज्ञातव्यानि तावदेव अस्ति तत्र एतावत् पर्यन्तम् उक्त्वा इदानीं द्वितीया विभक्तिविषयः अत्र तत्र द्वितीया इति कारकद्वितीया उपपदद्वितीया कर्मप्रवचनीयद्वितीया इति सर्वम् अत्र सम्पन्नम्। इदानीम् अग्रिमे वर्गे वयं तृतीया विभक्तिं पश्यामः। माधव महोदयः अस्ति खलु? वदामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ श्री गुरुभ्यो नमः। श्री कृष्ण।